अथ विनियोगः। ॐ अस्य श्री छिन्नमस्ता मंत्रस्य भैरवऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वय बीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम्। भास्वन्मण्डलमध्यगाम्निषन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः। ॐ अस्य श्री छिन्नमस्ता मंत्रस्य भैरवऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वय बीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम्। भास्वन्मण्डलमध्यगाम्निषन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः। ॐ
अस्य श्री छिन्नमस्ता मन्त्रस्य भैरव ऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वय बीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम् भास्वन्मण्डलमध्यगाम्यशन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः ॐ अस्य श्री छिन्नमस्ता मन्त्रस्य भैरव ऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वय बीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम् भास्वन्मण्डलमध्यगाम्यशन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः ॐ
अस्य श्रीछिन्नमस्ता मन्त्रस्य भैरव ऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वयबीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम् भास्वन्मण्डलमध्यगाम्यशन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः ॐ अस्य श्रीछिन्नमस्ता मन्त्रस्य भैरव ऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वयबीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम् भास्वन्मण्डलमध्यगाम्यशन्नं विकीर्णालकं स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा। अथ विनियोगः ॐ
अस्य श्रीछिन्नमस्ता मन्त्रस्य भैरवऋषिः सम्राट छन्दः छिन्नमस्ता देवता ह्रीङ्कारद्वयबीजं स्वाहा शक्तिः अभीष्टसिद्धये पाठे विनियोगः। अथ ध्यानम् भास्वन्मण्डलमध्यगाम्यछन्नं विकीर्णालकम् स्फारस्यं प्रविवटगलात् स्वरुधिरं वामे करे बिभ्रमीं यामासक्तरतिस्मरा परिगतां सौख्यं निजे डाकिनी वर्ण्यौ परिदृश्य मोदकलितां श्रीछिन्नमस्तां भजे। अथ मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा छिन्नमस्ता कवचो। ॐ बीजात्मिका देवी मुण्डकर्त्री धरापरा हृदयं पातु सा देवी वर्णिनी डाकिनी युता। श्रीं ह्रीं हूं ऐं चैव देवी पूर्वस्यां पातु सर्वदा सर्वाङ्गं मे सदा पातु छिन्नमस्ता महाबला। वज्रवैरोचनीये हुं फट् बीजसमन्विता उत्तरस्यां तथाग्नौ च वारुणेनैर्हृतेवतु इन्द्राक्षी भैरवी चावासीताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इदं कवचमज्ञात्वा यो जपे छिन्नमस्तकां नातस्य फलसिद्धिः स्यात् कल्पकोटिशतैरपि। अथ छिन्नमस्तका कवचं सम्पूर्णम्। ॐ श्रीं ह्रीं क्लीं वज्रवैरोचनीये ह्रीं ह्रीं फट् स्वाहा।